हरि ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामचं पुरुषाणाम् अश्वपूर्वां रथमन्ध्या हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये शीर्वादेवी जुषताम कां सुस्मिता हिरण्यप्राकारां मान्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्राप्रभांसा यशसा ज्वलन्ती श्रियं लोके देवजुष्टमुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत्थ बिल्वः तस्य फलानि तपसा नोदन्तु मायान्तराक्षाश्च बाह्या अलक्ष्मीः उपेतु मादेवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृन्दी ददातु मे क्षुप्तिपाशामलां ज्येष्ठाम् अलक्ष्मीं नास्यामहम् अभूतिं समृद्धिं च सर्वान् निर्गुण्मे गृहात् गन्धद्वारां दुराद्धारा नित्यपुष्टां कर्षिणीम् ईश्वरीं सर्वभूतानां तमिहोपहवये श्रियं मनसः कामामाकुतिं वाचः सत्यमशिमहि पशूनारूपमनस्य मयि श्रीं श्रेयतां यशः कर्दमेन प्रजाभूता मयि सम्भवकर्दं श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपहं शस्त्रञ्जुसिद्धानि चिल्कितवसमे गृहे श्री च देवी मातरं श्रियं वासय मे कुले आद्रायः करणीं यष्टि सुवर्णा हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आद्रां पुष्करणीं पुष्टिपिङ्गला पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रबुद्धं गावो दास्यश्वान् पिन्देय पुरुषानहं यं शुन् प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशच्च श्रीकामः सततं जपेत।